हे मुनिश्रेष्ठ, अहं भवतां कृते किं कर्तुं शक्नोमि? राम नाम भयविनाशकः, रामेणाभिहता निशाचरजमो इति उच्यते। न कदापि कोऽपि खलप्रवृत्तिः रामस्य पुरतः स्थातुं शक्नोति। अतः ताडकातः संरक्षणार्थं विश्वामित्रमहर्षिः दशरथं वदति, ज्येष्ठं ते हे नृपते देहि मे सुतं, एक एष कर्तुमलं यज्ञरक्षः।
चापबाणमपि गृहाण चापबाणमपि गृहाण अन्वेषतु इच्छति चेत् अन्वेषतु इच्छति चेत् त्वदनुज सुखं ज्येष्ठं ते हेनुपते देहि मे सुतं एकैषः सुमनं यज्ञरक्षणम्